పంకముద్రిత వక్షసం శ్రియః పతిమహం వందే శ్రీవైకుంఠనికేతనం పంచరాత్ర ప్రవక్తారం ఆద్యం నారాయణం గురుం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే యస్యద్విరదవక్త్రాద్యాః పారిషద్యాః పరస్సతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. భక్తులందరూ ప్రాణాయామాన్ని చేయండి. ప్రాణాయామ విధానం తెలిసిన వారు ప్రాణాయామాన్ని చేయండి. భక్తர்கள் எல்லாருமே ప్రాణాయామத்தை பண்ணுங்கோ. సంకల్ప ముద్రలో కూర్చోండి. భక్తులందరూ సంకల్ప ముద్రలో కూర్చోండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం తెలియని వారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. பக்தர்கள் எல்லாருமே சங்கல்ப முத்திரையில் உக்காந்துக்கோங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜயவீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காமியமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் ராஜத்வாரே சர்வகாரிய அனுகூலதா சித்தியர்த்தம் ஆரோக்கிய திருடகாத்திர வஜ்ரசரீராபிவிருத்தியர்த்தம் லோகக்ஷேமார்த்தம் ஸ்ரீ பத்மாவதி ஸ்ரீனிவாச கிருபாகடாட்ச சித்தியர்த்தம் கல்யாண மகோத்சவம் ஆச்சாரிய முகேன அத்ய கரிஷ்யே. சர்வம் ஸ்ரீ வெங்கடேஷார்ப்பணமஸ்து. கோவிந்தா.
मादेव जनाः पुनन्तु मनबोधिया पुनन्तु विश्वाजवः जातवेदपवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीज्यते अग्ने कृत्वा कृतो गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विटतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तयामतन्तस्य धामाद्येषु वयक्स्यामपतयोरगीणां वैश्वानरो शक्तिभिर्मा पुनातु पातुः प्राणेने शिरोमयो भूः या वा पृथिवीपकसापयोभिः कृतावली यज्ञिजे मा पुनीताम् मृगद्भिस्तविदस्तिभिः परिशिष्टैर्देव वन्मभिः अग्रे दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा यत्पावमानीरच्छेति कृतिभिः सम्भृतकमरसम् सर्वकमसभूतमस्नाति परितं मातरिस्वना पावमानीर्यो अध्येति कृतिभिः सम्भृतकमरसम् तस्मै सरस्वती दुहे क्षीरको सर्पिर्मधोदकम् पावमाने स्वस्तिगणीः सुदुघाघिपकस्वतीः कृतिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगोहितं पावमानीत्यसन्तुरः यमल्लोकपथो अमुं कामान् समर्थयन्तुनः देवीर्देवैः समाभृताः पावमाने स्वस्तिगणीः सुदुघाभिघृतच्युतः कृतिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगोहितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु वा प्राजापत्यं पवित्रं सतोद्यामको हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्त्या वरुणस्य वीच्या यमो राजा प्रवृणाभिपुनातु मा जातवेदां मोर्चयन्त्या पुनातु भूर्भुवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतके दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातभेदजं सन्नो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः।
नक्षत्रम् अग्निः देवता अग्नेः रुजः सा प्रजापतेति प्रजापतेः धातुः सोमस्य ऋचे स्वाहा ऋचे स्वाहा कृते स्वाहा भासे स्वाहा ज्योतिषे स्वाहा प्रजापतिः प्रजापतिः देवता नक्षत्रं सोमः देवता आर्द्रा नक्षत्रं रुद्रः देवता पुनर्वसु इति पुनः वसुः नक्षत्रम् अदितिः देवता तिष्यः नक्षत्रं बृहस्पतिः देवता श्रेषाः नक्षत्रं सर्पाः देवता मघाः वितरः देवता फल्गुनी इति नक्षत्रम् अर्यमा देवता फल्गुनी इति नक्षत्रं भगः देवता हस्तः नक्षत्रं सविता देवता चित्रा नक्षत्रम् इन्द्रः देवता स्वाती नक्षत्रम् वायुः देवता विशाखे इति विशाखे नक्षत्रम् इन्द्राग्नि इति इन्द्र अग्नि देवता अनुराधा इत्यनुराधाः नक्षत्रम् मित्रः देवता रोहिणी नक्षत्रम् इन्द्रः देवता विचृताविति विचृतौ नक्षत्रम् पितरः देवता आषाढाः नक्षत्रम् आपः देवता आषाढाः नक्षत्रम् विश्वे देवाः देवता श्रोणा नक्षत्रम् विष्णुः देवता श्रविष्ठाः नक्षत्रम् वसवः देवता शतभिषकिति शता नक्षत्रम् इन्द्रः देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रम् अजः एकपादित्येकपादे देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रम् अहिः बुद्ध्यः देवता रेवती नक्षत्रम् कोशा देवता अश्वयुजावित्यश्वयुजौ नक्षत्रम् अश्विनौ देवता बभरणीरित्यबभरणीः नक्षत्रम् यमः देवता पूर्णा पश्चात् यद् देवाः अदधुः मधुः च माधवः च वासन्तिकौ ऋतो इति शुक्रः च शुचिः च ग्रीष्मौ ऋतो इति नभः च नभस्या च वार्षिकौ ऋतो इति इषः च ऊर्जा च शारदौ ऋतो इति सहः च सहस्या च हैमन्तिकौ ऋतो इति तपः च तपस्याः च शैशिरौ ऋतो इति अग्नेः अन्तःश्वेष इत्यन्तः शेषः असि कल्पेताम् द्यावा पृथिवी इति द्यावा पृथिवी कल्पन्ताम् आपः कोटधीः कल्पन्ताम् अग्नयः पृथक् मम जैष्याय सव्रता इति सा व्रताः ये अग्नयः समनस इति सा मनसः अन्तरा द्यावा पृथिवी इति द्यावा पृथिवी शैशिरौ ऋतो इति अभीति कल्पमानाः इन्द्रम् इव देवाः अभीसमिति विशन्तो संयदिति स यद् च प्रचेता इति प्रचेताः सूर्यः अग्नेः सोमस्य सूर्यस्य उग्रा च भीमा च पितॄणां यमस्य इन्द्रस्य ध्रुवा च पृथिवी च देवस्य सवितुः मरुताः वरुणश्च धर्त्री च धरित्री च मित्रावरुणयोरिति मित्रावरुणयो मित्रस्य धातुः प्राची च प्रतीची च वसूना
रुद्राणाम् आदित्यानां ते अधिपतय इत्यधिपतयः तेभ्यः नमः ते नः मृडयन्तु ते यं दुष्मः या च नः द्वेष्टितं वः जम्भे दधामि सहस्रस्य प्रमेति प्रमा असि सहस्रस्य प्रतिमेति प्रतिमा असि सहस्रस्य विमेति विमा असि सहस्रस्य उन्मेच्युतुमा असि सहस्रः असि सहस्राय इमाः मे अग्ने इष्टकाः धेनवः सन्तु एका च शतं च सहस्रं च अयुतं च नियुतमिति नियुतं च प्रयुतमिति प्रयुतं च अद्भुतं च यद्भुतं अद्भुतम्। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। ನಮಃ ಪದ್ಮಾವತ್ಯೈ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ತಾಯಿ ಮತ್ತು ಶ್ರೀನಿವಾಸ ದೇವರು ಅತ್ಯಂತ ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಅಲಂಕೃತರಾಗಿ ಸಿಂಹಾಸನದಲ್ಲಿ ವಿರಾಜಿಸುತ್ತಾ ಪಾಂಚರಾತ್ರಾಗ ಮುಕ್ತ ಪ್ರಕಾರವಾಗಿ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಭಕ್ತರ ಪರವಾಗಿ ಅರ್ಚಕ ವರೇಣ್ಯರಿಂದ ಪಡೆದುಕೊಳ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ತಾಯಿಯ ದಿವ್ಯವಾದಂತಹ ಈ ಉತ್ಸವದಲ್ಲಿ ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ಸ್ತುತಿಸ್ತಾ ಇದ್ದಾರೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಬಂದಂತಹ ಭಕ್ತರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದಿಂದ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದು. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ. ಅದಾದ ನಂತರ ತಾಯಿಯ ಎಡಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಶ್ರೀನಿವಾಸ ದೇವರ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸಿಕೊಡತಕ್ಕಂತಹದ್ದು. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ತೆಂಗಿನಕಾಯಿ ಅದರ ಮೇಲೆ ಮಾಲೆ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕ್ಷೀರದಿಂದ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಅರ್ಪಿಸಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಕನ್ಯಾದಾನ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡಲಿದ್ದಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ತದನಂತರ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕುರಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ, ನಂತರ ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡಿ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ನೆರವೇರಿಸಿಕೊಡಲಿದ್ದಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದಲ್ಲಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೆ ಪಾಂಚರಾತ್ರ ಆಗಮವನ್ನು ಅನುಸರಿಸುತ್ತಾ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ತಾಯಿಯ ವಿಶೇಷವಾದಂತಹ ಪೂಜೆಯನ್ನು ಮಾಡುತ್ತಾ ಲೋಕ ಕಲ್ಯಾಣವನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾರೆ. ಇಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಈಗ ವಿಶೇಷವಾದಂತಹ ಕಂಕಣ ಧಾರಣೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ವೀಕ್ಷಿಸಲಿದ್ದೇವೆ. ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ದಾರಗಳನ್ನು ಇರಿಸಿದ್ದಾರೆ, ಕಂಕಣಗಳನ್ನು ಇರಿಸಿದ್ದಾರೆ. ಇಂತಹ ಆ ಕಂಕಣಗಳಲ್ಲಿ ನಾಗರಾಜ ಅನಂತ ವಾಸುಕಿ ಶೇಷನನ್ನು ಆಹ್ವಾನಿಸುತ್ತಾರೆ. ಅಂತಹ ಆ ಕಂಕಣಗಳಲ್ಲಿ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಒಂದನ್ನು ಕಟ್ಟುವಂತಹದ್ದು, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಒಂದು ಕಂಕಣವನ್ನು ಕಟ್ಟತಕ್ಕಂತಹದ್ದನ್ನು ಮಾಡಲಿದ್ದಾರೆ. ಇದನ್ನು ರಕ್ಷಾಬಂಧನ ಅಂತಲೂ ಕೂಡ ಕರೀತಾರೆ, ವಿವಾಹ ದೀಕ್ಷೆ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಕರೆಯುತ್ತಾರೆ. ಇದು ಆ ಭಗವಂತನಿಗೆ ಈಗ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ತಾ ಇದ್ದಾರೆ. ಹರೇ ಶ್ರೀನಿವಾಸ ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಶ್ರೀವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ಆ ಗೋವಿಂದನ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡುತ್ತಾ ಈ ಕಂಕಣ ಧಾರಣೆ ಎನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ವೀಕ್ಷಿಸೋಣ. ಇದೇ ರೀತಿಯಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟಲಿದ್ದಾರೆ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರೊಂದಿಗೆ ಸ್ವಾಮಿಯನ್ನು ಕೂಡ ನಾವು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ಈ ಕಂಕಣ ಧಾರಣೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಇದೆಲ್ಲವೂ ಕೂಡ ಲೋಕಕ್ಕೆ ಕಲ್ಯಾಣವನ್ನು ಉಂಟು ಮಾಡುವಂತೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ನಡೆಸಿಕೊಡುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಇದಾಗಿದೆ. ಯಮೈವೇಶ ವೃಣತೆ ತೇನ ಲಭ್ಯ ತಸ್ಯೈಷ ಆತ್ಮ ವಿವೃಣತೆ ತನೂಂ ಸ್ವಾಮ್ ಎಂಬುದಾಗಿ ಉಪನಿಷತ್ತು ತಿಳಿಸಿದಂತೆ ಆ ಭಗವಂತ ಯಾರನ್ನು ತನ್ನ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳಬೇಕು ಅಂತ ಅಂದುಕೊಳ್ತಾನೋ ಅಂಥವರಿಗೆ ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟು ತನ್ನ ಈ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಅದೇ ರೀತಿಯಾಗಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಕೂಡ ತಮ್ಮ ಈ ಉತ್ಸವದಲ್ಲಿ ಭಕ್ತರನ್ನು ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಮಾಡಿ ಭಕ್ತರಿಂದ
ವಿಶೇಷವಾದಂತಹ ಸೇವೆಯನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾ ಲೋಕ ಕಲ್ಯಾಣವನ್ನು ತಾಯಿ ಉಂಟು ಮಾಡ್ತಾ ಇರತಕ್ಕಂಥದ್ದು. ಸೃಷ್ಟಿ ಸ್ಥಿತಿ ಪ್ರಳಯ ಸರ್ಗ ಮಹಾವಿಭೂತಿ ವೃತ್ತಿ ಪ್ರಕಾಶ ನಿಯಮಾವೃತಿ ಬಂಧ ಮೋಕ್ಷಾ ಯಸ್ಯಾ ಅಪಾಂಗ ಲವಮಾತ್ರತ ಊರ್ಜಿತಾ ಸಾ ಶ್ರೀಃ ಯತ್ಕಟಾಕ್ಷ ಬಲವತಿ ಅಜಿತಂ ನಮಾಮಿ. ನಮಃ ಪದ್ಮಾವತಿ. ओद्धादिशां रन्दिः ओषधीनां वत्सरेण सविताम् अन्नाः अधिच्छन्दः इत्यदि छन्दः छन्दः अजातशत्रुस्योनाः अस्तु त्वमत्रयस्त्रिगं स इति त्वमत्रयस्त्रिगं भुवनस्य पतिवस्वत्व आदयिति विवस्वते वाते अभीति नः कृतवतीति कृतावतिः सवितः आधिपत्यैरित्याधिपत्यैः आशानः अस्तु ध्रुवादिशां विष्णुपत्नीति विष्णुपत्नी अघोरा अस्य ईशाना सहसहाया मनोदा बृहस्पतिः मातरिश्वा उत वायुः सन्धुवाना इति सन्धुवानाः वाताः अभिदिनः गृह्णन्तु स्तम्भ इति विस्तम्भः दिवः धरुणः पृथिव्याः अस्य ईशाना जगतः विष्णुपत्नी इति विष्णुपत्नी विश्वव्यजा इति विश्वावजाः जयन्ती सुभोतिरिति सुभोतिः शिवानः अस्तु अदितिः उपस्थयित्युपास्ये वैश्वानरः नः पूज्या अन्विति नः अद्य अनुमतिरित्यनुमतिः अन्विति इति अनुमत इत्यनुमतिः त्वं कया नः चित्तः येति भुवते कः अद्य युङ्के घृणाहि घटवतीति घटावतिः सवितः आधिपत्यैरित्याधिपत्यैः वयस्पतिः आशानः अस्तु ध्रुवा दिशां विष्णुपत्नीति विष्णुपत्नीः अघोरा अस्य ईशाना सहसहाया मनोदा बृहस्पतिः मातरिश्वा उत वायुः सन्धुवाना इति सन्धुवानाः वाताः अभीतिनः गृह्णन्तु स्तम्भ इति विस्तम्भः स्तम्भ इति विस्तम्भः दिवः धरुणः पृथिव्याः अस्य ईशाना जगतः विष्णुपत्नीति विष्णुपत्नीः विश्वव्यचा इति विश्वव्यचाः जयन्ती सुभोतिरिति सुभोतिः शिवानः अस्तु अदितिः उपस्थयित्युपास्ये वैश्वानरः नः पूज्या पृष्टः दिवि अन्वितिनः अद्य अनुमतिरित्यनुमतिः अन्विति इति अनुमत इत्यनुमते त्वं कया नः चित्रः येति भवते कः अद्य रुद्रामण्यवे उदो इति ते इषवे नमः नमः ते अस्तु धन्वने बाहुभ्यामिति बाहुभ्यामुत ते नमः या ते इषुः शिवतमेति शिवतमः शिवां बभूव ते धनुः शिवा शरव्या तवतया नः रुद्रा ते रुद्रा शिवातनोः अघोरा बाबकाशिनीत्यबाबकाशिनी तया नः तनुवा आसन्दमये दिशां तपजाः गिरिसन्ते गिरिसन्दा अभीति जागसी
गिरिसन्तेति गिरिसन्ताहस्ते बिभर्षि अस्तवे शिवां गिरित्रेति गिरित्रातां कुरु पुरुषं जगति शिवेनावचसा त्वा गिरिशा अच्छा यथा नः सर्वं यते जगते अयक्ष्वं स्मना इति सोमनाः असत् अधीति अवोचते प्रथमादैव्यः भिषगे अहीन च सर्वान् जम्भयन् सर्वाचायातु धान्य इति यातु धान्यः असौ यः अरुणः वृता बभ्रो इति सुमङ्गलः ये च इमां रुद्राः अभितः सुताः सहस्रशः असौ यः अवसत्पतीत्यवसत्पती नीलग्रीवैति नीलग्रीवः विलोहित इति विलोहितः उदायनम् गोपा इति गोपाः अदृशन् अदृशन् उतहार्यगिच्युदाहार्यः उदायनम् विश्वा भूतानि सह दृष्टः प्रणयाति नः नमः अस्तु नीलग्रीवायेति नीलग्रीवाय सहस्राक्षायेति सहस्राक्षाय मेढुषे अथो इति ये अस्य सत्त्वानः अहं तेभ्यः अकरं नमः प्रीतिमुञ्च धन्वनः त्वाम् उभयोः आत्मीयोः याः च हस्ते इषवः परेदिताः भगव इति भगवः वपा अवदत्येत्यवदत्य धनुः त्वाम् सहस्राक्षेति सहस्रा अक्षाशते सुध इति सदा इषुधे निषीर्येति निषीर्यशल्यानां मुखा शिवः नः सुमना इति सुमनाः भवापिज्यमिति धनुः कपर्दिनः विशल्य इति विशल्यः बाणवानिति बाणावान् उत अनेसन् अस्य इषवः आभुः अस्य संगतिः याते ष्टमेति पीडोतमाहस्ते बभूव ते धनुः दया अस्मान् विश्वदः त्वाम् अयक्ष्मया अपरीति भुजा नमः तेः अस्तु आयुधाय अनाथदायेत्यना तदाय धृष्णवे उभाभ्याः उत तेः नमः बाहुभ्यामिति बाहुभ्यां तव धन्
धन्वने परीति ते धन्वनः हेतिः अस्मान् वृणक्तो विश्वतः अथो इति यः इषुधिरिति शोधिः तव आरे अस्मदे नीति देहितां नमः हिरण्यवाहवैति हिरण्यावाहवे सेनान्य इति सेनान्ये दिशां च पदये नमः नमः वृक्षेभ्यः हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां पदये नमः नमः पिञ्जराय त्विषीमद इति त्विषीमदे पशीनां पदये नमः नमः बभ्रषाय विव्याधिन इति विव्याधिने अन्नानां पदये नमः नमः हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानां पदये नमः नमः भवस्य हेत्यै जगतां पदये नमः नमः रुद्राय आतताविन इत्यातताविने क्षेत्राणां पदये नमः नमः सूताय वनानां पदये नमः नमः रोहिताय सपदये वृक्षाणां पदये नमः नमः मन्त्रिणे वाणिजाय कक्षाणां पदये नमः नमः भुवन्तये वारिवस्कृतायेति वारिवः कृताय ओषधीनां पदये नमः नमः उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयत इत्याक्रन्दयते पत्तीनां पदये नमः नमः कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय निव्याधिन इति निव्याधिने व्याधिनीनामित्याव्याधिनीनां व्याधिनीनां पदये नमः नमः ककुभाय निषङ्गिन इति निषङ्गिने सेनानां पदये नमः नमः निषङ्गिन इति निषङ्गिने सुधीमत इति सुधीमते तस्कराणां पदये नमः नमः वञ्चते परिवञ्चत् इति परिवञ्चते स्थायूनां पदये नमः नमः निचेरव इति चेदवे परिचरायेति परिचराय अरण्यानां पदये नमः नमः श्रिकाव्यभ्य इति श्रिकाव्यः जिघागंसद्भ्य इति जिघागंसतेभ्यः मुष्णता पदये नमः नमः असिमद्भ्य इत्यसिमतेभ्यः नक्तं चरद्भ्य इति चरतेभ्यः प्रकृन्तानामिति प्राकृन्तानां पदये नमः नमः उष्णीषिणे गिरिचरायेति गिरिचराय कुलुञ्चानां पदये नमः नमः इषुमद्भ्य इति इषुमतेभ्यः धन्वाविभ्य इति धन्वाविभ्यः च वः नमः नमः आतन्वानेभ्य इत्यातन्वानेभ्यः प्रतिदधानेभ्य इति प्रतिदधानेभ्यः च वः नमः नमः आयच्छद्भ्यगित्यायच्छतेभ्यः विसृजद्भ्य इति विसृजतेभ्यः च वः नमः नमः अस्यद्भ्य इत्यस्यतेभ्यः विद्यद्भ्य इति विद्यतेभ्यः च वः नमः नमः आसीनेभ्यः शयानेभ्यः च वः नमः नमः स्वपद्भ्य इति स्वपते जाग्रद्भ्य इति जाग्रतेभ्यः च वः नमः नमः तिष्ठद्भ्य इति तिष्ठतेभ्यः धावद्भ्य इति धावतेभ्यः च वः नमः नमः सभाभ्यः सभापतिभ्य इति सभापतिभ्यः च वः नमः नमः अश्वेभ्यः अश्वपतिभ्य इत्यश्वपतिभ्यः च वः नमः नमः आव्याधिनीभ्य इत्याव्याधिनीभ्यः विविध्यन्तेभ्य इति विविध्यन्तेभ्यः च वः नमः नमः उगणाभ्यः त्रिगंहतेभ्यः च वः नमः नमः गृत्सेभ्यः गत्सपतिभ्य इति गत्सपतिभ्यः च वः नमः नमः व्रातेभ्यः व्रातपतिभ्य इति व्रातपतिभ्यः च वः नमः नमः गणेभ्यः गणपतिभ्य इति गणपतिभ्यः च वः नमः नमः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्य इति विश्वरूपेभ्यः च वः नमः
महाभ्य इति महतेभ्यः क्षुल्लकेभ्यः च वः नमः नमः रथेभ्य इति रथेभ्यः रथेभ्यः च वः नमः नमः रथेभ्यः रथपतिभ्य इति रथपतिभ्यः च वः नमः नमः सेनाभ्यः सेनानेभ्य इति सेनानेभ्यः च वः नमः नमः क्षत्रेभ्य इति क्षत्रेभ्यः सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः च वः नमः नमः दक्षभ्य इति दक्षाभ्यः रथकारेभ्य इति रथकारेभ्यः च वः नमः नमः कुलालेभ्यः कर्मारेभ्यः च वः नमः नमः पुञ्जिष्टेभ्यः निषादेभ्यः च वः नमः नमः इषुकृभ्य इति सुकृतेभ्यः धन्वकृभ्य इति धन्वकृतेभ्यः च वः नमः नमः मृगयोभ्य इति मृगयो स्वनेभ्य इति स्वनेभ्यः च वः नमः नमः स्वभ्य इति स्वपतिभ्य इति स्वपतिभ्यः च वः नमः नमः भवाय च रुद्राय च नमः सर्वाय च पशुपतय इति पशुपतये च नमः नीलग्रीवायेति नीलग्रीवाय च सिद्धिकण्ठायेति सिद्धिकण्ठाय च नमः वर्जुने च व्युप्तकेशायेति व्युप्तकेशाय च नमः सहस्राक्षायेति सहस्राक्षाय च शतधन्वन इति शतधन्वनेः च नमः गिरिशाय च शिविष्टायेति शिविष्टाय च नमः मेढोत्तमायेति मेढोत्तमाय च इषुमत इति इषुमते च नमः ह्रस्वाय च वामनाय च नमः वर्षीयसे च नमः वृद्धाय च संवृद्धन इति वृद्धने च नमः ग्रियाय च प्रथमाय च नमः आशवे जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च अवस्त्वन्यायेत्यवस्त्वन्याय च नमः श्रोतस्याय दीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजायेति च अपरजायेत्यपराजाय च नमः मध्यमाय च अपगल्भायेत्यपगल्भाय च नमः जघन्याय च बुद्धिजाय च नमः सौभ्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः उर्वद्याय च खल्याय च नमः स्वस्याय च अवसान्य चेत्यवधान्याय च नमः वन्याय च नमः श्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः आशुषेणायेत्याशु च आसुरथायेत्यासुरथाय च नमः सूराय च अवभिन्दत इत्यवा नमः वर्मिणे च वरोधिने च नमः बिल्मिने च कवचिने च नमः सुताय च सुतसेनायेति सुता सेनाय च नमः दुन्दुभ्याय च आहनन्यायेत्याहनन्याय च नमः धृष्णवे प्रमृषाय च नमः दूताय च प्रहितायेति नमः निषङ्गिन इति निषङ्गिने च इषुधिमत इति सुधिमते च नमः तीक्ष्णे शव इति तीक्ष्णा आयुधिने च नमः स्वायुधायेति सु आयुधाय च सुधन्वन इति सुधन्वने च नमः सुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमः नाट्याय च वैसन्ताय च नमः कूप्याय च अवर्ष्याय च नमः वर्ष्याय च अवर्ष्याय च नमः
आराध्याय च विद्युत्यायेति विद्युत्याय च नमः ईध्याय च आगप्याये तप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपायेति वास्तु आयाच्च श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादभग्यस्तपन्नभितपन्ने रोचनो रोचमानशोभन शोभमानकल्याणाः
नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संगाय च पशुपतये इति पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधायेत्यग्रे वधाय च दूरे वधायेति दूरे वधाय च नमः अन्ध्रे च हनीयसे च नमः वृक्षेभ्यः हरिकेशेभ्य इति हरिकेशेभ्यः नमः ताराय नमः सम्भवगिति सम्भवे च मयो भव इति मयः भवे च नमः शङ्करायेति शङ्कराय च मयस्करायेति मयः कराय च नमः शिवाय च शिवतरायेति शिवातराय च नमः तीर्थ्याय च कूल्याय च नमः पार्त्याय च अपार्त्याय च नमः उत्तरणायेति प्रातरणाय च उत्तरणायेत्युत्तरणाय च नमः आदात्यायेत्यादात्याय च आदात्यायेत्यादात्याय च नमः सत्याय च फेन्याय च नमः सत्याय च प्रवाक्यायेति प्रवाक्याय च पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన
ॐ